दर्शकाः साम्प्रतं सम्प्राप्ता सङ्गीतप्रस्तुतिवेला। प्रिय प्रेक्षकाः, सङ्गीतप्रस्तुतिक्रमे एतस्मिन् संस्कृतसङ्गीतनिर्झरीं श्रुत्वा मानसिकं सुस्वास्थ्यमपि समनुभवन्तु भवन्तः। रोगान् शेषान् पाहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताश्रयतां प्रयान्ति। रोगान् शेषान् पाहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताश्रयतां प्रयान्ति। दर्शकाः, अस्य अङ्कस्य अर्धहोरात्मकः अवधिः प्रायः अवसीयते अधुना। अतः वार्तावलीं वीक्ष्य यथा भवन्तः सततं नैकान् सन्देशान् प्रेषयन्ति, तथैव एतस्य अङ्कस्य विषये अपि स्वीयाः भावनाः अधोलिखितेषु सङ्केतस्थलेषु अवश्यं प्रेषयन्तु। आगामि सप्ताहे अस्मिन्नेव काले पुनरागमिष्यामः। तावत् योगजनकाय नमनाञ्जलिं समर्प्य अद्यतने कार्यक्रमे विरामं घोषयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अथ योगानुशासनं योगश्चित्तवृत्तिनिरोधः योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपेव स्थानं तदा द्रष्टुः स्वरूपेव स्थानं वृत्तिसारूप्यमितरत्र वृत्तिसारूप्यमितरत्र